कंसाणुर्मर्दनं देवकी परमानंदम कृष्ण वंदे जगद्गुरुम। आज 9 जून और गीता के 7वें अध्याय का 22वां श्लोक। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। ओम वसुदेवसुतं देवं कंसाणुर्मर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। ओम श्री परमात्मे नमः। श्रद्धया अर्जुन उवाच। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरं व्यक्तं तेषां के योगवित्तमाः। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्युपेतास्ते मे युक्ततमामते। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। ये त्वक्षरमनिर्देश्यमव्यक्तं पर्युपासते सर्वत्र एकं चिन्त्यं च कूटस्थं चलं ध्रुवम्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। संयमेन्द्रियग्रामं सर्वत्र सम्बुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतिते रते। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्वाप्यते। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। ये सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येन योगेन मां ध्यायन्ते उपासते। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। तेषामहं समुद्धर्ता मृत्संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। मय्येव मनः धत्स्व मयि बुद्धिं निवेशयसि मय्येव त्यूर्ध्वं न संशयः। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मां यच्छाप्तुं धनञ्जय। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। अभ्यासेऽपि समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। अथैतदप्रसक्तोऽसि कर्तुम् उद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मा। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्। सतया श्रद्धया युक्तस्तस्य राधन्मीयते लभते च तते कामान् मय्येवाभितान्।
श्रेयो हि ज्ञानमभ्यासाज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागात् शान्तिरनन्तरं स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् अद्वेष्टा सर्वभूतानां मैत्रा करुणा एव च निर्ममो निरहङ्कारः समदुःखः सुखः च मे स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् सन्तुष्टः सत्तं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः मे प्रियः स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् यस्मान्नोदिते लोको लोकान्नोदिते च हर्षामर्षभयोद्वेगैर्मुक्तो यः स मे प्रियः स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यथा सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् यो न हृष्यति न द्वेष्टि न शोचति न काञ्चति शुभाशुभपरित्यागी भक्तिमान् स मे प्रियः स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् समाशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समासङ्गविवर्जिता स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतास्तिर्मति भक्तिमान् मे प्रियो नृः स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् ये तु धर्म्यामृतमिदं यथोक्तं परिपास्ते श्रद्धानां मत्परमा भक्तास्तेति मे प्रियः स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याशास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नाम द्वादशोऽध्यायः हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत् श्रीकृष्णार्पणमस्तु सोम भूयात् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् ओम वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान् स तया श्रद्धया युक्तस्तस्याराधनमीयते लभते च ततः कामान् मय्येवाभितानि तान्। ओम अर्थ वह पुरुष उस श्रद्धा से युक्त होकर उस देवता का पूजन करता है और उस देवता से मेरे द्वारा ही विधान किए हुए उन इच्छित भोगों को निसंदेह प्राप्त करता है। ओम शांति शांति शांति।